श्रीवरदराजस्तोत्रम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवन्तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवन्तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः
विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः
तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो
यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी
सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः
वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकम् पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः
हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः
शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्ट्रीकृत काञ्चीपुरवराश्रितः
ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नघः यथोक्तकारिणामाढ्यो यज्ञभृद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाडीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम् इति श्री नारदपुराणे वरदराजस्तोत्रम् सम्पूर्णम्।